નમસ્કાર પ્રિય દર્શક મિત્રો આજના આ વિડીયોમાં આપણે સાંભળીશું ગણપતિ દાદાના એકસો આઠ નામ જો વિડીયો પસંદ આવે તો લાઇક અને શેર કરજો અને ચેનલને સબસ્ક્રાઈબ જરૂરથી કરજો કમેન્ટમાં જય ગણેશ લખવા ખાસ વિનંતી ઓમ ગજાનનાય ગણાધ્યક્ષાય નમઃ ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ धैमातुराय नमः ॐ द्वविमुखाय नमः ॐ प्रमुखाय नमः ॐ सुमुखाय नमः ॐ कृतिने नमः ॐ सुप्रपाय नमः ॐ सुखनिधये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिन्धनाय नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजठराय नमः ॐ हर्स्वग्रीवाय नमः ॐ महोदराय नमः ॐ मदुत्कटाय नमः ॐ महावीराय नमः ॐ मन्निन्त्रणे नमः ॐ मङ्गलस्वराय नमः ॐ प्रमदाय नमः ॐ प्रथमाय नमः ॐ प्राज्ञाय नमः ॐ विघ्नकर्ते नमः ॐ विघ्नहर्ते नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ वाक्पतये नमः ॐ शृङ्गारिण नमः ॐ अश्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शीघ्रकारिणे नमः ॐ शाश्वताय नमः ॐ बल नमः ॐ बलोत्तिथिताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ पुष्णे नमः पुष्करुक्षिप्तवारिणे नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकृते नमः ॐ चामीकरप्रभाय नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकर्त्रे नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ कुमारगुरुवे नमः ॐ अक्षुभ्याय नमः ॐ कुञ्जरासूरभञ्जनाय नमः ॐ प्रमुदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कामिने नमः ॐ कपित्थपंसप्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणे नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जिमन्मथाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ ज्यायसे नमः ॐ यक्षकिन्नेर्सेविताय नमः ॐ गङ्गासुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अभीष्टवरदाय नमः ॐ ज्योतिषे नमः ॐ भक्तनिधये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्ताय नमः ॐ अप्राकृतपराक्रमाय नमः ॐ सत्यधर्मिणे नमः ॐ सखये नमः ॐ सर्साम्बुनिधये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्किणीमेखालाय नमः ॐ समस्तदेवतामूर्तये नमः ॐ सहिष्णवे नमः ॐ सततु स्थिताय नमः ॐ विघातकारिणे नमः ॐ विश्वग्दशे नमः ॐ विश्वरक्षाकृते नमः ॐ कल्याणगुरुवे नमः ॐ उन्मत्वेषाय नमः ॐ अपराजिते नमः જગદાધારા નૈશ્વર્યપ્રદાય ન આક્રાંતચિદિદ પ્રભવે ન વિઘ્નેશ્વરાય નહી શ્રી ગણેશ અષ્ટોતર શતનામાવલી સંપૂર્ણ પ્રિય મિત્રો મને સાંભળવા બદલ આપ સૌનો ખૂબ ખૂબ આભાર જો આજનો આ વિડીયો તમને પસંદ આવ્યો હોય તો ચેનલને સબસ્ક્રાઈબ જરૂરથી કરજો વિડીયોને લાઇક અને શેર કરજો અને કમેન્ટમાં જય શ્રી ગણેશ લખવા ખાસ નમ્ર વિનંતી આપ સર્વેને મારા જય શ્રી કૃષ્ણ